कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ षष्ठोऽध्यायः। श्रीशुक उवाच नन्दपतिवच शौरेर्न मृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पातागमशङ्कितः। कंसेन प्रहिता घोरा पूतना बालघातिनी शिशुञ्चचार निघ्नन्ति पुरग्रामव्रजादिषु न यत्र श्रवणादीनि रक्षोघ्नानि स्वकर्मसु कुर्वन्ति शाश्वतां भर्तुर्यातु धान्यस्य तत्र हि साखेचर्येकदोपेत्य पूतनानन्दगोकुलं योषित्वा माययात्मानं प्राविशत्कामचारिणी तां केशवन्दव्यतिशक्तमल्लिकां बृहन्नितम्बस्तनकृच्छमध्यमां सुवाससंकम्पितकर्णभूषण त्रिशूलषट्कुन्तलमण्डिताननां वल्गुष्मितापाङ्गविसर्गवीक्षितैर्मनोहरन्तीं वनितां व्रजौकसाम् अमंशतां भोजकरेण रूपिणीं गोप्यश्रियं द्रष्टुमिवागतां पतिं बालगृहस्तत्र विचिन्वति शिशून् यदच्छयानन्दगृहे सदन्तकं बालं प्रतिच्छन्न निजोरुतेजसं ददर्श तल्पेऽग्निमिवाहितं धशी विबुध्यतां बालकमालिकाग्रहं चराचरात्मा सन्मीलिते क्षणः अनन्तमारोपयदङ्कमन्तकं यथोरगं सुप्तमबुद्धिरज्जुदिः तां तीक्ष्णचित्तामतिवामचेष्टितां वीक्षान्तराकोशपरेच्छदाशिवत् वरस्त्रियं तत्प्रभया च धर्षिते निरीक्षमाणे जननी यतिष्ठतां तस्मिन् स्तनं दुर्जरवीर्यमुल्बणं घोराङ्कमादाय शिशोर्ददावथ गाढं कराभ्यां भगवन् प्रपीड्य तत् प्राणैः समं रोषसमन्वितोऽपिवत् सा मुञ्चालमिति प्रभाषिणी निष्पीड्यमानाखिलजीवमर्मणि विवृत्य नेत्रे चरणौ भुजौ मुहुः प्रस्विन्नगात्रा क्षिपतिरुरोदः तस्यास्वनेनात् गवीररंहसा सादृर्महीद्यौश्च चचालसग्रहा रसादिशश्च प्रतिनेदिरे जनाः पेतुक्षितौ वज्रनिपातशङ्कया निशाचरित्थं व्यथितस्तनाव्यशुर्व्यादाय केशांश्चरणौ भुजौ अपि प्राशार्यगोष्ठे निजरूपमास्थिता वज्राहतो वृत्त इवापतन्नप पतमानोऽपि तद्देह स्त्रीगव्युन्तरद्रुमान् चूर्णयामाश राजेन्द्र महदासीत तद्भुतम् ईशामात्रोग्रदष्टास्यं गिरिकन्दरनाशिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम् अन्धकूपगभीराक्षं पुलिनारोहभीषणं बद्धसेतुभुजौ वङ्घ्रि शून्यतोयहृदोदरं सन्तत्रशुस्म तद्वीक्ष्य गोपागोप्यः कलेवरं पूर्वं तु तन्विष्वनित भिन्नहृत्कर्णमस्तकाः बालं च तस्या उरसि क्रीडन्तं मकुतो भयं गोप्यस्तूर्णं समभ्येत्य जग्रहुर्जातसम्भ्रमाः यशोदारोहिणीभ्यां ताः शमं बालस्य सर्वतः रक्षां विदधिरे सम्यक् गोपुच्छभ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरजसार्भकं रक्षां चक्रुश्च सकृता
द्वादशाङ्गेषु नामभिः गोप्यः संस्पृष्टसलिला अङ्गेषु करयो पृथक् नश्यात्मन्यथ बालस्य बीजन्यासमकुर्वत अव्याधजोङ्घ्रिमणिमास्तव जान्वथोरु यज्ञोऽच्युतकटितटं जठरं हयास्यः हृत्केशवस्त्वदुर ईशयनस्तु कण्ठं विष्णुर्भुजं मुखमुरोक्रमैश्वरकं चक्रग्रतः गदो हरिरस्तु पश्चात् तत्पार्श्वयोर्धनुरशी मधुहाजनस्य कोणेषु शङ्ख उरगाय उपर्युपेन्द्र त्राक्षक्षितौ हलधरः पुरुषः समन्तात् इन्द्रियाणि हृषीकेशः प्राणान्नारायणो वतु श्वेतद्वीपपतिश्चित्तं मनोयोगेश्वरो वतु कृष्णगर्भस्तु ते बुद्धिम् आत्मानं भगवान् परः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः व्रजन्तमव्याद्वैकुण्ठ आशीनं त्वां श्रियपतिः भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो यातु धान्यश्च कूष्माण्डायैर्भकग्रहा भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः कोटरा रेवती ज्येष्ठा पूतना मातृकादयः उन्मादाये यपस्मारा देहप्राणेन्द्रियद्रुह स्वप्नदृष्टा महोत्पाता वृद्धबालग्रहाश्च ये सर्वे नश्यन्तु ते विष्णोर्नामग्रहणभीरवः। श्रीशुक उवाच इति प्रणयबद्धाभिर्गोपीभिः कृतरक्षणं पाययित्वा स्तनं माता सन्न्यवेश यदात्मजं तावन्नन्दादयो गोपा मथुराया व्रजं गताः विलोक्य पूतनादेहं बभूवुरतिविस्मिताः नूनं वतर्षि सञ्जातो योगेशो वा समाससः स एव दृष्टो हुत्पातो यथाः नकदुन्दुभिः कलेवरं परशुभिर्छित्त्वा तत्ते व्रजौकशः दूरे क्षिप्ता वयवशो न्यदहन् काष्ठधिष्ठितं दह्यमानस्य देहस्य धूमश्चा गुरुसौरवः उत्थितः कृष्णनिर्भुक्त सपद्याहतपाप्मनः पूतनालोकवालग्नि राक्षसीरुधिराशना जिघांसयापि हरये स्तनं दत्त्वापशद्गतिं किं पुनः श्रद्धया भक्त्या कृष्णाय परमात्मने यच्छन् प्रियतमं किं नु रक्ता सन्मातरो यथा परभ्यां भक्तहृदयस्ताभ्यां वन्द्याभ्यां लोकवन्दितैः अङ्गं यस्या समाक्रम्य भगवानपि वत्सनं यातु धान्यपि सा स्वर्गम् अवाप जननी गतिं कृष्णभुक्तस्तनक्षीराः किमु गावो नु मातरः पयांसि यासामपि वत् पुत्रस्नेहाश्नुतान्ययं भगवान् देवकीपुत्रः कैवल्याद्यखिलप्रदः तासामविरतं कृष्णे कुर्वतीनां सुतीक्ष्णं न पुनः कल्पते राजन् संसारो ज्ञानसम्भवः कटधूमस्य सौरभ्यम् अवघ्राय व्रजौकशः किमिदं कुत एवेति वदन्तो व्रजमाययुः ते तत्र वर्णितं गोपैः पूतनागमनादिकं श्रुत्वा तन्निधनं स्वस्ति शिशोच्चाशन् सुविस्मिताः नन्दः स्वपुत्रमादाय प्रीत्यागतमुदारधीः मूर्धन्युपाघ्राय परमां मुदं लेभे कुरुद्वः य एतत्पूतनामोक्षं कृष्णास्यार्हकमद्भुतं शृणुया श्रद्धया मृत्यो गोविन्दे लभते रतिं। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्या संहितायां दशमस्कन्धे पूर्वार्धे षष्ठोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।